ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वात्रिंशत्तमश्लोकतः एकवारम् उच्चारणं कुर्मः। अवच्छिन्नश्चिदाभासः अवच्छिन्नश्चिदाभासः तृतीयः स्वप्नकल्पितः तृतीयस्वप्नकल्पितः विज्ञेयस्त्रिविधो जीवः विज्ञेयस्त्रिविधो जीवः तत्राद्यः पारमार्थिकः तत्राद्यः पारमार्थिकः अवच्छेदः कल्पितः स्यात् अवच्छेदः कल्पितः स्यात् अवच्छेद्यं तु वास्तवम् अवच्छेद्यं तु वास्तवम् तस्मिन् जीवत्वमारोपात् तस्मिन् जीवत्वमारोपात् ब्रह्मत्वं तु स्वभावतः ब्रह्मत्वं तु स्वभावतः अवच्छिन्नस्य जीवस्य अवच्छिन्नस्य जीवस्य पूर्णेन ब्रह्मणैकताम् पूर्णेन ब्रह्मण्यकताम् तत्त्वमस्यादिवाक्यानि तत्त्वमस्यादिवाक्यानि जगुर्नेतरजीवयोः जगुर्नेतरजीवयोः ब्रह्मण्यवस्थिता माया ब्रह्मण्यवस्था माया विक्षेपावृत्तिरूपिणी विक्षेपावृत्तिरूपिणी आवृत्त्याखण्डतां तस्मिन् आवृत्याखण्डतां तस्मिन् जगज्जीवौ प्रकल्पयेत्
जगज्जीवो प्रभवेत् ब्रह्मणि अवस्थिता माया। अर्थात एतत् संपूर्णं जगत् मायायाः कार्यमिति अस्माभिः उच्यते। परन्तु एषा माया स्वयं जडरूपा अस्ति। अतः स्वयं किमपि कर्तुं तु न शक्नोति। तस्मात् चेतनस्य आश्रय चेतनमस्ति। तस्मादुच्यते ब्रह्माश्रिता माया। माया ब्रह्मणः आश्रयेण एव तिष्ठति। अतः ब्रह्माश्रयेण स्थिता एषा माया संपूर्णस्य जगतः सृष्टिं करोति। संपूर्णस्य जगतः सृष्टिं करोति इति उक्ते सति जड़ चेतन रूप जगतः सृष्टिं करोति इति अस्माभिः अवगन्तव्यम्। जड़ चेतन रूप जगत् इत्युक्ते द्रष्टव्यं चेत् जीवश्च जगच्च इति उभयथा द्रष्टुं शक्यते अथवा उभयथा एवं पश्यामः। एवं चेत् एतद् यत् जगज्जीवरूपेण मायायाः एषा या सृष्टिः अस्ति सा सृष्टिः माया स्वयं कथं करोति। अतः पुनः इदानीं स्मारयति आद्य शंकराचार्यः जगद्गुरुः किं स्मारयति। विक्षेपावृत्तिरूपिणी एषा माया। अर्थात मायायाः विशिष्य शक्तिद्वयम् इत्युक्ते शक्तिद्वयम् इति वदामः चेत् शक्तिरूपेण स्वयं माया एव अस्ति। अतः शक्तिद्वयं किं, शक्तित्रयं किं, शक्तिचतुष्टयं किम्। पूर्वं यथा अस्माभिः इत्युक्ते उपनिषत्सु किं दृष्टं, सर्वविधशक्तिः अर्थात जगत् जगतः सर्वे पदार्थाः तेषां सर्वेषां पदार्थानां पृथक् पृथक् यत्किमपि सामर्थ्यमस्ति। यथा अग्नेः सामर्थ्यं, जलस्य सामर्थ्यम्, उत पृथिव्याः सामर्थ्यम्, उत पृथिव्यां ये ये पदार्थाः सन्ति तेषां द्रव्याणां पदार्थानां पृथक् पृथक् सामर्थ्यम्। अथवा भगवद्गीतासु यथा भगवान् श्रीकृष्णः सर्वेषाम् अहमेव इति स्वरूपतया वर्णनं करोति। तत्र पृथक् पृथक् प्रमुख पदार्थानाम् उल्लेखं कृत्वा तदहमेव, शशि अहमेव, सूर्यः अहमेव, सूर्यान्तर्गत प्रकाशः अहमेव, अग्निः अहमेव, अग्नेः शक्ति प्रकाश रूप शक्ति, दाहक रूप शक्ति अहमेव इति सर्वं कथनं यदस्ति तात्पर्यम् इत्युक्ते एतत् सर्वं पृथक् पृथक् शक्ति रूपेण विद्यमानं यदस्ति तद्। परन्तु मूलतः पश्यामः चेत् एतस्य इत्युक्ते मायायाः बलस्य शक्तेः वयं द्विधा विभागं कर्तुं शक्नुमः। शास्त्राणि द्विधा दर्शयन्ति। विक्षेपशक्तिः, आवृत्तिशक्तिः इति। आवृत्तिशक्ति इत्युक्ते आवरणरूपा शक्ति। विक्षेपशक्ति इत्युक्ते यदस्ति तस्य दर्शनं यथा न भवेत् तथा आवरणमिति। पुनः आवृतं यदस्ति तत्र एव अन्यत् यदस्ति तस्य दर्शनं तु नास्ति, परन्तु यद् नास्ति तस्य दर्शनमिति। अतः विक्षेपशक्त्या इति भवति। एवं अखण्डताम् आवृत्य अखण्डम् अद्वयं ब्रह्म यदस्ति तं ब्रह्म परमात्मानं आवृत्य तस्मिन् एव अर्थात तस्मिन् अखण्डे ब्रह्म परमात्मनि एव यत्र आवरणं कृतमस्ति, यदावृतमस्ति तत्र तस्मिन् एव तत्र एव
किं करोति जगज्जीवौ प्रकल्पयेत् जगतः जीवस्य च कल्पना करोति प्रकल्पयेत् प्रकल्पयति इत्युक्ते एवं दर्शयति एवं दर्शयति प्रकल्पयति इति पदप्रयोगात् अत्र किम् अवगम्यते वास्तविकतया इयं सृष्टिः नास्ति एव इति तात्पर्यम् एवं पूर्वश्लोके उक्तम् अस्माभिः तत् दृष्टमासीत् इदानीं पुनः जगज्जीवौ प्रकल्पयेत् इति उक्त्वा जगच्च जीवश्च इति एतद् यदुक्तं तद् मूलतः स्वभावेन जगत् किमर्थं च जीवः कः तस्य किं कार्यम् इति एवम् उभयम् अग्रे वर्णयति अग्रिमश्लोकं पश्यामः जीवोऽधीस्तश्चिदाभासः जीवोऽधीस्तश्चिदाभासः भवेद्भोक्ता हि कर्मकृत् भवेद्भोक्ता हि कर्मकृत् भोग्यरूपमिदं सर्वम् भोग्यरूपमिदं सर्वम् जगत्स्याद्भूतभौतिकम् जगत्याद्भूतभौतिकम् जीवोऽधीश्चिदाभासः भवेद्भोक्ता हि कर्मकृत् भोग्यरूपमिदं सर्वम् जगत्याद्भूतभौतिकम् जीवः धीस्थः चिदाभासः भवेत् भोक्ता हि कर्मकृत् भोग्यरूपम् इदं सर्वं जगत् स्यात् भूतभौतिकम् इति पदक्रमः अस्ति धीस्थः चिदाभासः हि कर्मकृत भोक्ता जीवः इदं सर्वं भूतभौतिकं जगत् भोग्यरूपं स्यात् स्यात् इति क्रियापदस्य उभयत्रपि अन्वयः धीस्थः चिदाभासः हि कर्मकृत् भोक्ता जीवः भवेत् भवेत् अस्ति क्रिया तथैव इदं सर्वं भूतभौतिकं जगत् यदस्ति तद् किं भवेत् किं स्यात् भोग्यरूपं स्यात् पश्यामः अर्थम् धीस्थः चिदाभासः धीः इत्युक्ते बुद्धिः अंतःकरणम् अंतःकरणस्य कृते बुद्धिशब्दस्य प्रयोगः धीः इत्यस्य प्रयोगः इति क्रियते हृदयम् अपि इति उच्यते कदाचित् अंतःकरणं मनः इति पदेन उच्यते यथा यत्र श्लोकादिषु मात्रादिकम् अधिकृत्य रचनायां यस्य शब्दस्य उपयोगः यस्य उपयोगेन कार्यं सिद्ध्यति तद् एवं भिन्न भिन्न रूपेण अंतःकरणमेव इदमेव अंतःकरणं भिन्न भिन्न पदैः कदाचित् संसूच्यते अत्र धीः शब्दस्य अर्थः अस्ति अंतःकरणम् धीः अर्थात अंतःकरणं तस्मिन् स्थितः तस्मिन्
तिष्ठति इति तत्स्थः। धीः अंतःकरणम् अंतःकरणे तिष्ठति इति अंतःकरणे तिष्ठति इति तस्मिन् स्थितः। अत्र द्रष्टव्यम् सर्वव्यापकं ब्रह्म चैतन्यं सर्वत्र अस्ति। सर्वत्र अस्ति चेत् अंतःकरणे अपि अस्ति खलु। अंतःकरणे अपि अस्ति। इदानीम् अंतःकरणे अपि अस्ति एवं चेत् तस्य व्यापकत्वेन अंतःकरणे अपि यदि अस्ति तर्हि तद् यत् विद्यमानं तत् किमस्ति चित् चैतन्यम्। चैतन्यं तु सर्वेषु पदार्थेषु सर्वत्र लभ्यते खलु। यथा अंतःकरणे अस्ति तथैव यत्र अंतःकरणं नास्ति तत्रापि भवेत् खलु। अतः सर्वत्र अस्ति एतस्मात् केवलम् एतेन एव कारणेन तस्मिन् जीवत्वं नैव आरोप्यते। अर्थात एतदेव आत्मचैतन्यं ब्रह्म जीवः इति तत्र न उच्यते। जीवः इति तर्हि कुत्र उच्यते? यत्र एतस्य आत्मचैतन्यस्य चैतन्यस्य आभासः अपि वर्तते। इत्युक्ते अंतःकरणमस्ति तस्मिन् अंतःकरणे चैतन्यं तु सर्वत्र विद्यते तस्मादस्ति एव, परन्तु तत्र चैतन्यस्य आभासः अपि अस्ति। अतः चैतन्यस्य आभासः एव चिदाभासः इति उच्यते। चिदाभासः कुत्र? अंतःकरणे। अतः वारं वारं अहं स्मारयामि चैतन्यं यदधिष्ठानं लिंगदेहश्च यः पुनः चिच्छाया लिंगदेहस्थः तत्संगो जीवोच्यते। स्मरणे स्यात् सर्वेषां यत् अधिष्ठान चैतन्यम् इति एकं लिंगदेहश्च पुनः पुनः यः लिंगदेहः द्वयम् अभवत्। पुनः तस्मिन् लिंगदेहे चैतन्यस्य छाया चिच्छाया एतत्त्रयं मेलयित्वा इत्युक्ते अयं संघः एव समूहः एव जीवः इति उच्यते। अतः तदेव अत्र व्याख्यायां निर्दिशति। धीस्थः यः चिदाभासः सः एव जीवः। धीस्थः चिदाभासः एव जीवः अस्ति। यथा भित्तिः अस्ति अथवा थिएटर इत्यादिषु तथा स्क्रीन वर्तते। इदानीं यः प्रकाशः सर्वत्र अस्ति सः प्रकाशः तत्र यत्र स्क्रीन अस्ति तत्रापि वर्तते खलु। वर्तते। यथा भित्तिः अस्ति वॉल अस्ति तत्र प्रकाशः सामान्यतया वर्तते, परन्तु सूर्यस्य प्रकाशं यदि केनचित् माध्यमेन स्वीकृत्य अन्यत् स्थानं प्रति किञ्चित् परिवर्तयामः तर्हि तस्य प्रकाशस्य प्रतिबिम्बनं तत्र गच्छति। यत्र सर्वत्र प्रकाशः अस्ति एव तत्रैव सूर्यस्य प्रकाशः यः परावर्तितः दर्पणादि माध्यमेन तदा परावर्तितः प्रकाशः तत्र विशिष्य दृश्यते खलु। एतदेव उच्यते तस्य सूर्यस्य आभासः। इत्युक्ते सूर्यस्य प्रकाशः सर्वत्र वर्तते, परन्तु तस्य
विशेषतया आभासः अभवत्। एवमेव सर्वत्र विद्यमानं चैतन्यम् अस्ति, परन्तु अंतःकरणे तस्य विशेषतः प्रतिफलनं भवति, तदेव अस्ति आभासः। अतः अयम् आभासः एव धीस्थः, अयम् आभासः एव जीवः इति उच्यते। परन्तु अत्र किञ्चित् वैशिष्ट्यं किं प्राप्यते? अयं धीस्थः चिदाभासः एव कर्मकृत् कर्मभोक्ता च। चिदाभासः ही अर्थात चिदाभासः एव कर्मकृत् अथवा ही इति केवलं केवलं कुर्मः चेत् धीस्थः चिदाभासः यः जीवः इति उच्यते सः एव, न तु यस्य चिदः अयम् आभासः तच्चित् न कर्मकृत् न च भोक्ता इति ही पदेन ज्ञातव्यम्। अर्थात अयं जीवः एव कर्मकर्ता भवति। पूर्वम् अस्माभिः उक्तमस्ति तत्र चिदाभासकारणेनैव चिदाभासत्वेनैव अंतःकरणे प्रमातृत्व शक्तिः उत्पद्यते। माया स्वयं शक्तिः अस्ति, परन्तु चैतन्यस्य आश्रयेन सा एव शक्तिः विभिन्न रूपेण दृश्यते। अंतःकरणे इयं शक्तिः चैतन्याश्रिता इयं शक्तिः किं प्रभावं जनयति? प्रमातृत्वम् उत्पादयति। प्रमातृत्वम् इत्युक्ते सर्वविध पदार्थानां ज्ञान शक्तिः। अतः ज्ञान शक्तिः क्रियाशक्तिः इति उच्यते खलु। तो ज्ञान शक्तिः तदेव अस्ति प्रमातृत्वम्। प्रमा प्रमा इत्युक्ते ज्ञानम्। अतः प्रमातृत्वं प्रमाता तदेव चिदाभासः, अयं चिदाभासः प्रमाता भवति। यदा प्रमाता भवति इत्युक्ते कस्यचित् पदार्थस्य यदा बोधः भवति, यदा बोधः भवति तर्हि तस्मिन् पदार्थे आरोपणं भवति। किम् आरोपणम्? अयं पदार्थः योग्याय मम कृते कार्याय भविष्यति, अर्थात तस्मिन् आकर्षणम् उत्पद्यते। यदा आकर्षणम् उत्पद्यते तदा तस्य पदार्थस्य प्राप्तिरूपभावः उत्पद्यते। एतदहं प्राप्नोमि इति विचारः भवति। यदा प्राप्तिभावः उत्पद्यते, प्राप्तुम् इच्छा भवति, तदा कर्म प्रवृत्तिः तत्र जायते। यदा प्रवृत्तिः भवति तदा प्रवृत्त्या कर्मणा तस्य प्राप्तिः भवति। यदा तस्य प्राप्तिः भवति तदा तस्य उपयोगः। तस्य उपयोगः एव इत्युक्ते तस्य भोगः। यदा भोगः क्रियते आहत्य यः प्रयासं करोति प्रयत्नं करोति तत् प्राप्नोति, प्राप्य सः एव तस्य भोगमपि करोति। एवं चेत् अयं जीवः एव कर्मकृत् इति उच्यते। कर्मकृत् इत्युक्ते कर्मकर्ता, कर्मणां कर्ता इति भवति। कर्मकर्ता सः एव भोगमपि करोति, अतः भोक्ता भवेत् इति। इत्युक्ते जगत् जीवः इत्यनयोः जीवः अयं कर्मकृत् कर्मकर्ता कर्मकर्तृ भोक्तृ च इति जीवे प्राप्यते। कर्मकर्तृत्वं भोक्तृत्वं च जीवे प्राप्तम्। अतः जीवः इति कर्मकृत् कर्मभोक्ता च कर्मफल भोक्ता च। जगत् इत्युक्ते किम्? जगत् भूतभौतिकम्। भूतभौतिकम् इत्युक्ते एतानि यानि पंचभूतानि सन्ति तेषां पंचभूतानामेव कार्यम्। अतः भूतानाम् अथवा भूतेन संबद्धम् अथवा भूतैः संबद्धम् अथवा भूतेभ्यः जातम् इति भौतिकम्। तद्धितत्वेन भौतिक शब्दः भविष्यति। भौतिकम्
सर्वं भूतेभ्यः जातम् उत्पन्नमिति। एवं एतद् भूतेभ्यः जातम् उत्पन्नं यदस्ति तत् तदेव जगत्। वयं पूर्वमेव पठितवन्तः तत्त्वबोधेऽपि। इदं सम्पूर्णं जगत् कुतः उत्पन्नं? ब्रह्माण्डान्तं जगत् सृजति इति उक्तं खलु। अतः ब्रह्माण्डान्तम् इत्युक्ते ब्रह्माण्डपर्यन्तं, ब्रह्माण्डपर्यन्तम् इत्युक्ते सृष्टौ यत् किमपि अस्ति तत् सम्पूर्णम् आगतम्। यत् दृष्टम् अदृष्टम् इहलोकसम्बद्धम्, इहलोकः लोके नास्ति अन्यलोकः उच्यते, तत्सर्वं सम्बद्धं सः लोकः इहलोक परलोक पर्यन्तं सर्वमपि। यत्र गन्तुं शक्यते न शक्यते तत्सर्वमपि एतत् ब्रह्माण्डमस्ति। एतत् ब्रह्माण्डं सम्पूर्णं यदस्ति तद् तस्मिन् ब्रह्माण्डे इति एकं पदं। ब्रह्माण्डे भिन्न भिन्न पदार्थाः सन्ति। सर्वेपि पदार्थाः पंच इन्द्रियैः एव भोग्याः भवन्ति। कदाचित् रूपं तस्य चक्षुरिन्द्रियद्वारा पश्यामः, कदाचित् तस्मिन् रूपेण सह रसोऽपि वर्तते। यथा आम्रफलं तस्य रूपमस्ति, अतः आम्रफलमपि दृष्ट्वा किं फलम् इति उच्यते खलु। कदाचित् केसरफलं वा अन्यत् फलं वा भिन्न भिन्न नामानि भवन्ति तस्य। रूपं तस्य गन्धः, पुनः तत् यदा भुज्यते तदा तस्य आस्वादनेन आस्वादः अपि। एवं भिन्न भिन्न रूपेण यत् अत्र त्रिधा चतुर्धा इन्द्रियाणाम् उपयोगः, कर्मेन्द्रियाणाम् उपयोगः प्राप्त्यर्थं हस्तात् प्राप्यते, कर्त्यते, अनन्तरं पुनः भोगः। भोगः यदा क्रियते तदा तस्य रसनेन्द्रियद्वारा रसास्वादः, चक्षुरिन्द्रियद्वारा रूपस्वादः, त्वगिन्द्रियद्वारा ग्रहणेन तस्य स्पर्शद्वारा तदपीकस्वादः, गन्धेन्द्रियद्वारा पुनः तस्य गन्धग्रहणम्। एवं सर्वमपि कार्यम् इन्द्रियाणां द्वारा सम्भवति। आहत्य एषः एकः पदार्थः जगति सर्वपदार्थानां कदाचित् एकेन इन्द्रियेण भोग्यं, कदाचित् एकतः अधिक इन्द्रियैः अपि भोग्यं भवति। आहत्य एकः अपि पदार्थः तादृशः नास्ति यः भोगाय न भवेत्। अतः कदाचित् दुःखं प्राप्तुं, क्रोधं प्राप्तुं, सुखम् अथवा दुःखम् इति अनुभवितुं भिन्न भिन्न रूपेण सर्वेषां पदार्थानाम् उपयोगः भवत्येव। आहत्य एतत् सम्पूर्णं भूतभौतिकं जगत् यदस्ति सर्वं जगत् इदं किमस्ति? भोग्यरूपमस्ति। अतः जीवः जगत् एवं जगज्जीवौ यत् मायया प्रकल्पितौ, जीव जगज्जीवौ यौ मायया प्रकल्पितौ तत्सर्वं तेषु तयोर्मध्ये तयोः जीवः इति कः, जगत् इति किम् इति अत्र निर्दिष्टम्। अधिकः विचारः अस्माभिः करणीयः तत्र। इदानीम् एतत् सर्वं यत् प्राप्तम् अस्ति तत् स्वरूपतः किम् इति तत् पुनः अग्रिमश्लोकद्वारा निर्दिशति। अग्रिमश्लोकं पश्यामः। अनादिकालमारभ्य अनादिकालमारभ्य मोक्षात् पूर्वमिदं द्वयम् पूर्वमिदं द्वयम् व्यवहारे स्थितं तस्मात् व्यवहारे स्थितं तस्मात् उभयं व्यावहारिकम् उभयं व्यावहारिकम्।
अनादिकालमारभ्य अनादिकालमारभ्य मोक्षात् मोक्षात् पूर्वमिदं पूर्वमिदं द्वयम् द्वयम् व्यवहारे व्यवहारे स्थितं स्थितं तस्मात् तस्मात् उभयं उभयं व्यावहारिकम्। व्यावहारिकम्। अनादिकालम् आरभ्य मोक्षात् पूर्वम् इदं द्वयम् व्यवहारे स्थितं तस्मात् उभयं व्यावहारिकम्। इदानीम् उभयस्य अर्थात द्वयोः अपि पदार्थयोः इत्युक्ते जगतः जीवस्य च व्यवहारः क्रियते खलु। जीवः कर्म द्वारा अर्थात कर्तृत्वं प्राप्य पुनः भोग द्वारा फलोपभोग द्वारा भोक्तृत्वं प्राप्य व्यवहारं करोति। अतः जीवः व्यवहारकर्ता इति अभवत्। तथैव यान् पदार्थान् अधिकृत्य व्यवहारं करोति ते सर्वेपि पदार्थाः व्यवहार्याः भवन्ति। अतः व्यवहारकर्ता व्यवहार्यश्च इति उभयम्। एतत् उभयं यदस्ति तद् कदा आरभ्य अस्ति? अहं भवान् भवति इति यदा यदा चिन्तयामः एतत् जन्म एतस्मात् पूर्वमपि जन्म तस्मात् पूर्वमपि जन्म तस्मात् पूर्वमपि जन्म तस्मात् पूर्वमपि जन्म कदा आरम्भः इति वक्तुं न शक्यते। अतः एकेन पदेन वक्तव्यं चेत् किम्? अनादिकालतः। यस्य कालस्य आदिः प्राप्तुं न शक्यते तदुच्यते अनादिः। अनादिकालमारभ्य अनादिकालतः अस्ति किं किं जीवश्च तथैव जगतपि। एतत् जगतपि अनादिकालतः आरभ्य किमस्ति? यदा बालकस्य जन्म भवति तदा बालकाय भोक्तुं किमपि आवश्यकं खलु। यद्यपि तस्य दन्ताः न सन्ति तथापि तस्य पोषणाय भोक्तुं परमात्मा मातुः शरीरे क्षीरं स्थापयति। तदेव क्षीरान्नपानमस्ति, तदेव अन्नं तस्य। एवं क्षीरम् इति भोग्यं कदा अभवत्? यदा भोक्ता भोक्ता भोक्तुं पदार्थं प्राप्नुयात् तदर्थं भोग्यस्य अपि उत्पत्तिः। एवं यदा जीवः अनादिकालतः अस्ति तर्हि तेषां जीवानां भोग्याय भोग्यमपि कदा आरभ्य भवेयुः? अनादिकालतः भोग्यपदार्थाः अपि। अतः जगत् जीवः इति उभयमपि अनादिकालतः अस्ति। अस्तु अनादिकालतः अस्ति परन्तु जीवत्वरूप आरोपणम् अज्ञानेन अस्ति। अज्ञानम् एकः तादृशः पदार्थः अस्ति यस्य निवृत्तिः भवति ज्ञानेन। यदा ज्ञान प्राप्ति भवति तदा अज्ञानं निर्गच्छति। अहं न जानामि इति यदा वदामः तदा तस्य एव पदार्थस्य कश्चन यदा स्वरूपबोधनं कारयति तदा अहं न जानामि इति वयं वक्तुं शक्नुमः? नैव। तदा जानीमः अथवा इदानीं ज्ञातवान् इति यदा भवति तदनन्तरं
पुनः ज्ञातः एव इति। अतः अज्ञानस्य निवृत्तिः भवति। कदा आरभ्य अहमस्मि जीवः, कदा आरभ्य एतस्य ब्रह्मात्मचैतन्यस्य जीवः इति आरोपणम् अभवत्? अनादिकालतः। यतो हि अहं न जानामि, परन्तु अहं यदा ज्ञातवान् स्वरूपतः अहं कः इति ब्रह्मात्मरूपबोधः यदा भवति, तदा पुनः अहं ब्रह्मास्मि इति बोधे सति तत्र अज्ञानम्, अहं यत् स्वरूपं स्वात्मानम् अहं न जानामि स्म, तद् अज्ञानम् इदानीम् अस्ति नास्ति इत्युक्ते जीवत्व आरोपणं यदा अभवत्, तदनन्तरम् अयं जीवः स्वभावतः ब्रह्म चैतन्यमेव एवं यदा जानाति, तदा तस्य जीवत्व रूप आरोपणस्य समाप्ति भवति, निवृत्ति भवति। अतः किमुच्यते? मोक्ष प्राप्ति। यावत् कालं जीवभावः अस्ति तावत् कालपर्यन्तं जन्म मरणम् इत्यनयोः मध्ये अन्ये सर्वे विकाराः। अतः जीवभावत्व भावः यः आसीत् तस्य जीवभावस्य यदा निर्वर्तनम् अभवत्, अहं ब्रह्म इति, अहममुकः यदा आसीत्, अहं मनुष्यः, अहं स्त्री, अहं पुरुषः, अहं स्त्री इति चिन्तयति चेत् स्त्री समस्याभिः सह तेन युद्धं करणीयम्, अहं पुरुषः इति चिन्तयति चेत् पुरुष समस्याभिः सह तेन युद्धं करणीयम्, अहं देहः इति चिन्तयति चेत् देहरोगाः सन्ति तैः सह तेन युद्धं करणीयम्, औषधं सर्वं प्राप्तव्यम्। नाहं देहः, नाहं स्त्री, नाहं पुरुषः इति यदा ज्ञातं चेत् तदानीं देहः देहरूपेण तिष्ठति, अहं तु स्वयं देहधर्माः मयि न सन्ति यदा भवति, तदा देहे कष्टं चेत् देहेन सह तादात्म्यम् इत्यस्मात् अहं तत् कष्टम् अनुभूय अपि नाहम् अनुभवामि इति बोधः तस्य भवेदेव। अतः एतद् यद् उक्तम् इत्युक्ते जीवरूप भावः यः इति भावः यदा प्राप्तः, तदा जीवरूपेण ये ये धर्माः तत्र प्राप्ताः आसन् देहादीनां, ते सर्वे धर्माः इदानीं निर्गताः। एवं चेत् तत्र बन्धनम् इत्युक्ते तत् जगत् एव, जगतः भावानाम् एव बोधः, तस्मिन् एव तादात्म्यम्, अतः जन्म मरणादिकं सर्वं यदस्ति तत् प्राप्तमासीत्, तस्मात् सः मुक्तः। अतः किमुच्यते? मोक्षः प्राप्तः इति। इत्युक्ते अनादिकालतः आरभ्य एतद् यद् जीवरूपत्वम् अथवा भोगरूप भोग्यरूप एतद् यदस्ति जगत्, तद् एतदुभयमपि। यतो हि अहं कः इति बोधः भवति चेत् तेन सह जगत् किम् इत्यपि बोधः भवति, तदपि जानाति। यतो हि जगतः अंशान् अधिकृत्य एव, देहादिकम् अधिकृत्य एव जीवभावः आसीत्। अतः जीवभावनिर्गमनम् इत्युक्ते जगदांशरूपनिर्गमनमेव। तत् एवं चेत् मोक्षात् पूर्वम् एतत् सर्वं तिष्ठति। यदा मोक्षः प्राप्तः, मोक्षः इत्युक्ते ऋते ज्ञानान्न मुक्तिः, ज्ञानम् एव मोक्षः अस्ति। अतः ज्ञान प्राप्ति समये, प्राप्ति काले एव एतद्द्वयमपि, एतद्द्वयम् इत्युक्ते जगज्जीवौ, जगच्च जीवश्च, जगद्भावः जीवभावः, अर्थात् एतदुभयमपि सर्वं यत् इत्युक्ते सम्पूर्णं ब्रह्माण्डमिति अत्र आगतमेव। एतद्द्वयं किमस्ति? तावत् कालमेव अस्ति। कदा आरभ्य अस्ति तस्य मूलं द्रष्टुं गन्तुम् आवश्यकता नास्ति।
न प्राप्यते, परन्तु एतत् नित्यमस्ति इति नास्ति। अतः साध्यमस्ति, वयं साधयितुं शक्नुमः इति तात्पर्यम्। एवं व्यवहारे स्थितं तस्मात्। कुत्र अस्ति एतत् जीवत्वं? व्यवहारेणेव, व्यवहारादेव, कल्पितमेव। वास्तविकतया आत्मचैतन्यं ब्रह्म तदेकमेव अस्ति, अद्वयं, तस्य स्पर्शः अपि नास्ति, असङ्गः। असङ्गः अयमात्मा, असङ्गं ब्रह्म चैतन्यं, तद् तस्मिन् जीवत्वमिति आरोपितमेव आसीत्। ज्ञानेन आरोपणं गतं, परन्तु आरोपण पर्यन्तं, यावत् काल पर्यन्तं जीवभावः अस्ति, किं करोति? व्यवहारं करोति। केन सह व्यवहारं करोति? जगता सह। इत्युक्ते जगद रूप यदस्ति, जगद रूपं यदस्ति, तस्मिन् एव, तेन सह एव तस्य सर्वः अपि व्यवहारः। अतः व्यवहारे वर्तते। एतस्मात् कारणात् किमुच्यते? एतद् उभयं व्यावहारिकम् इति अस्ति। तत् व्यावहारिकं जगत्, पुनः प्रातिभासिकं जगत्। व्यावहारिकं प्रातिभासिकं यदस्ति, इत्युक्ते एतद्द्वयमपि मिथ्या जगत्। एतद्द्वयमपि जगत् किमस्ति? मिथ्या अस्ति। मिथ्या अस्ति चेत् मिथ्या मिथ्या पदार्थानां प्रतीतिः तु भवति। यदा मिथ्या पदार्थानां प्रतीतिः भवति तर्हि तद् वास्तविकं किम्? अतः पारमार्थिकम्। एवं त्रिधा शब्दोत्पत्ति अस्ति। पारमार्थिकम् आत्म परब्रह्म परमात्म चैतन्यम् इति पारमार्थिकम्। तदेव परमात्म चैतन्यम् इदानीं चिदाभासत्वेन किमुच्यते? जीवः। अतः व्यवहारकर्ता जीवः अस्ति, तर्हि जीवः व्यावहारिकः अभवत्। अयं व्यावहारिकः जीवः परमार्थदृष्ट्या पश्यामः चेत् पारमार्थिकः। पारमार्थिकः इत्युक्ते यत्र आरोपणं तादात्म्यम् इत्यादिकं सर्वं किमपि नास्ति, शुद्ध चैतन्यम् इति। अतः शुद्ध चैतन्यं पारमार्थिकं भवेत्। तदेव अज्ञानेन मायाकार्येण जीवः इति। अतः जीवः व्यावहारिकः अभवत्। व्यवहारः आरोपणेन अस्ति, व्यावहारिकः जीवः। तथैव जगत् अपि व्यवहार्यं यदस्ति तत् सम्पूर्णं जगत्। अतः जगत् अपि किम् अभवत्? व्यावहारिकम्। स्पष्टम्? अग्रे पश्यामः। चिदाभासस्थिता निद्रा चिदाभासस्थिता निद्रा विक्षेपावृत्तिरूपिणी विक्षेपावृत्तिरूपिणी आवृत्य जीव जगति आवृत्य जीव जगति पूर्वे नूत्ने तु कल्पयेत्। पूर्वेणोक्ते तु कल्पयेत्। चिदाभासस्थिता निद्रा विक्षेपावृत्तिरूपिणी आवृत्य जीव जगति पूर्वेणोक्ते तु कल्पयेत्। चिदाभासस्थिता निद्रा विक्षेपावृत्ति रूपिणी आवृत्य जीव जगति
पूर्वे नूत्ने तु कल्पयेत्। चिदाभासस्थिता निद्रा। अत्र किमस्ति, यथा सर्वव्यापकं ब्रह्म चैतन्यं माया शक्ति द्वारा, अर्थात मायोपहितत्वेन, मायोपाधि द्वारा ईश्वरः, सः एव ईश्वरः संपूर्णं जगत् सृजति। इदानीं सः एव ईश्वरः इत्युक्ते तदेव चैतन्यम् अखिलमायामधिकृत्य मायिकः मायिनः परमेश्वरः इति यः उक्तः, तया एव मायया इत्युक्ते सा एव समष्टि माया। समष्टि रूपेण यदा संपूर्णं ब्रह्मांडम् इति वयं पश्यामः, तस्याः मायायाः कार्यम् इत्युक्ते माया एव तद्रूपेण अस्ति। इदानीं सा एव माया एकैकं पदार्थम् अधिकृत्य ताम् एव मायां यदि वयं पश्यामः, तदा व्यष्टिरूपेण इति उच्यते। एवमेव तदेव ब्रह्म चैतन्यं यः सर्वशक्तिमत्वेन परमेश्वरः इति उक्तः, तदेव ब्रह्म चैतन्यम् एकोऽहं बहुश्याम प्रजायेति इति एवं भिन्न भिन्न रूपेण पृथक पृथक उपाधिम् अधिकृत्य पृथक पृथक रूपेण यदा भवति, तदा तस्य एव ब्रह्मणः यच्चैतन्यत्वम् अत्र यदृश्यते तस्य ब्रह्मणः अस्ति। तस्मात् तस्मिन् ब्रह्मणि मायोपहितत्वेन ब्रह्मांडं रचयितुं यदि शक्तिः अस्ति, तर्हि एतस्मिन् ब्रह्मणि इत्युक्ते त्वयि मयि सर्वजीवेषु अपि सा शक्तिः भवेत् खलु। उपाधिम् अधिकृत्य तस्य सामर्थ्यं भवति। प्रजापतिः अस्ति, ब्रह्मा अस्ति, अतः तस्य उपाधिः विराट रूपेण अस्ति, विराट सृष्टिं करिष्यति। अहं त्वं भवान् भवति एतदुपाधिम् अधिकृत्य मनुष्य रूपेण देह अथवा देव रूपेण अथवा यत्किमपि भिन्न भिन्न पृथक् पृथक् योनयः सन्ति, तद्रूपेण अस्माकमपि तत् स्रष्टुं सामर्थ्यं भवेत् खलु। अतः तस्य सामर्थ्यस्य उल्लेखं सूचयित्वा इदानीं कथम् एतत् सर्वं व्यवहारं वयं कुर्मः, तद् व्यवहारम् अत्र दर्शयति। किं वदति? चिदाभासस्थिता। चिदाभासस्थिता इत्युक्ते चिदाभासः, चिदाभासः इत्युक्ते जीवः एव। जीवे यथा ईश्वरे परमात्मनि माया वर्तते किल, तथा माया एव जगत् संपूर्णं सृष्टं चेत् जीवे अपि माया अस्ति वा नास्ति? अस्ति, परन्तु सा माया अत्र अज्ञान रूपेण उच्यते, अविद्या रूपेण उच्यते। अविद्या इति माया, सा एव माया अविद्या रूपेण उच्यते। इदानीं तस्याः एव मायायाः इत्युक्ते अत्र उपाधिमधिस्याः अविद्यायाः अपि शक्तिः भवेत्। माया यथा ब्रह्म चैतन्यम् आवृत्य तत्र एव जगज्जीवौ मायया यथा प्रकल्पितौ, तथैव अविद्या अपि कुर्यात् खलु। कथं करोति? पश्यतु। चिदाभासस्थिता निद्रा। निद्रा इत्युक्ते
आवरण रूपा अस्ति, ज्ञान रूपा अस्ति। एषा निद्रा माया अविद्यायाः कार्यम् इत्युक्ते मायायाः कार्यम् इत्युक्ते अविद्या एव किं करोति? निद्रा काले यदा शयनं कुर्मः तदा एव निद्रा काले इयं शक्तिः इत्युक्ते विक्षेपावृत्ति रूप शक्तिः मायायाः एव कार्यमिदम्। अतः मायायां यथा शक्तिः तथैव अत्रापि शक्तिः अस्ति, परन्तु औपाधिकम् उपाधिरूपेण पश्यामः तर्हि उपादेः सामर्थ्यानुगुणम् अत्रापि कार्यं भवेत्। अतः विक्षेप रूप शक्तिः आवरण रूप शक्तिः अस्माकं किं कुर्मः? व्यावहारिकम् इदं यत् जगत् अस्ति सम्पूर्णं जगत् तत्र वयम् आवरणं कुर्मः। अनन्तरम् एकस्य नूतनस्य जगतः सृष्टिं कुर्मः। स्वप्नः स्वप्नसृष्टिः, अतः स्वप्नः अपि सृष्टिः उच्यते खलु, स्वप्नसृष्टिः। इदानीं विचारयतु, स्वप्नः यः अस्ति सः स्वप्नः कीदृशः अस्ति? स्वप्ने किं किं रचयामः? स्वप्ने यदस्ति तत्सर्वं व्यवहार कालस्य यत् जगत् अस्ति तद्रूपम् अस्ति, परन्तु तदेव नास्ति। तदेव नास्ति, तदेव भवति चेत् तद् अस्माकं हस्ते भवेत् खलु। स्वप्नकाले कुत्रचित् गत्वा धनं प्राप्तं चेत् तद्धनं हस्ते भवेत्, परन्तु नास्ति। अतः तद्रूपम् अस्ति परन्तु तदेव नास्ति। इत्युक्ते किं कृतम्? एतद् यद् रूपम् अस्ति तत्र एतद् रूपम् आच्छादितम्, एतस्मिन्नेव रूपे अन्यत् सर्वम् अस्माभिः तत्र उत्पादितम्। अतः सम्पूर्णं जीव सृष्टिः इति उच्यते। परमात्म सृष्टिः यत्र अयं व्यवहारः, जीव सृष्टिः तत्र अपरः व्यवहारः। अतः तत् तत्काले तत्तत् सर्वमपि तस्मिन् काले तद् सत्यवत् प्रतीयते। अर्थात स्वप्न काले स्वप्न सृष्ट्यां ये पदार्थाः सन्ति तेषां सर्वेषां व्यवहारः स्वप्न काले भवति, पुनः तत्सर्वं सत्यम् इव प्रतीयते। अतः कष्टं किमपि प्राप्तं चेत् स्वेदः अपि आगच्छति, सुखं किमपि प्राप्तं चेत् प्रफुल्लता अपि भवति, प्रसन्नता भवति। अतः तत्सर्वं तस्मिन् काले सत्यमिव भवति, परन्तु प्रबोधे सति मिथ्या भवति, तद् न भवति। तदेव किं दर्शयति? एवं जीव जगति कल्पयेत्। किं कथं? तदावृत्य, किम् आवृत्य इत्युक्ते एतदेव जीव जगत् यत् व्यावहारिकम् इदानीं व्यवहार काले वर्तते तदेव जीव जगत् किं करोति? आवृणोति। पुनः तत्र तादृक् रूपमेव। अतः अहम् इति एकः भवामि, मया सह मित्राणि भवन्ति अथवा शत्रवः भवन्ति, पशवः भवन्ति जीव पदार्थेषु, तथैव जड़ पदार्थेषु पर्वतादयः इत्युक्ते अचल पदार्थेषु। एवं भिन्न भिन्न सृष्टि भिन्ना सृष्टि यद् वर्तते तदेव किमस्ति? एतदेव जगत्, पुनः एतमेव जीवम् आवृत्य, पुनः अयमेव जीवः तया शक्त्या इत्युक्ते निद्रारूप शक्त्या किं करोति? भिन्नं संपूर्णं जगत् सृष्टिं रचयति। तदेव उच्यते स्वप्न सृष्टिः। अतः नूत्ने कल्पयेत्, अर्थात
नूतनं कल्पयति इत्युक्ते यत् पूर्वं दृष्टं जातं। यथा ब्रह्मा किं करोति, एकः ब्रह्मा आयुष्यं समाप्य यदा मोक्षं प्राप्नोति तदा पुनः अपर सृष्टि निमित्तम् अपरः ब्रह्मा आगच्छति स्वस्य तपोबलेन, तेन अनुष्ठानादिकं कृतमासीत् अतः तत् स्थानं प्राप्नोति, ब्रह्मा भवति। तदा ब्रह्मा भवति चेत् किं करोति, जगति किमपि नास्ति, नेत्रे उद्घाट्य पश्यति, अहमेव स्थितः अस्मि केवलम् एकस्मिन् पद्मासने, नास्ति किमपि। अतः किं करोति, पुनः पूर्वं यथा आसीत्, अतः सः अयं ब्रह्मा धाता विधाता पूर्वम् अकल्पयत्, धाता पूर्वम् अकल्पयत्, पुनः तदेव विचिन्त्य सृष्टिं करोति। तथैव अत्रापि अयं जीवः किं करोति, सृष्टिं करोति। यदा सृष्टिं करोति तदा स्वयमपि भवति, यतो हि सृष्टिकर्ता सः एव स्वयं क्रीडति। यदा स्वयं भवति अनन्तरं किमस्ति, अनन्तरम् अन्येषामपि निर्माणं करोति। अतः भिन्न भिन्न स्वरूपाः तत्र स्वरूपरूपेण तत्र जीवाः अन्ये पदार्थाः भवन्ति। अतः तद्यदन्यदस्ति तत्सर्वं नूतनमेव कल्पयति इत्युक्ते इदानीम् अहं मंगलगृहं गच्छामि अथवा अन्य गृहं गच्छामि, तत्र गत्वा एकं स्पेस निर्माणं करोमि, तदा स्पेस निर्माणाय किं करिष्यति, इतः एव सर्वं नेष्यति खलु। अतः इतः एव सर्वं नीतम् इत्युक्ते तत्र गत्वा एकं रचितं तथा अत्र नास्ति, अत्तादृशमेव अस्ति, परन्तु सर्वं नूतनमेव तत्र रचितं कल्पितम् इति। एवम् अभवत् एतस्य जीवस्य सृष्टिः। अर्थात जगत दृष्ट्या व्यावहारिकं पुनः व्यवहारे अपि जीवः सृष्टिं करोति इत्युक्ते सम्बन्धान् कल्पयति। अहं पिता, पुत्रः, माता, पति, पत्नी इत्यादि सम्बन्धान् कल्पयति। पुनः तत्र रागद्वेषम् उत्पादयति। मम अनुकूलं मम प्रतिकूलम्, अनुकूलम् अस्ति तत्र रागोत्पत्तिः, प्रतिकूलम् अस्ति तत्र द्वेषोत्पत्तिः। अतः रागद्वेषादिकं सर्वम् अस्माकम् एव सृष्टिः अस्ति, तदेव अस्ति जगत् संसारः। अतः जगत् अपि अत्र द्विधा द्रष्टुं शक्यते। अस्तु, सः एकः विषयः, परम् अत्र वास्तविकतया विवेचनाय एषः अंशः दृष्टः इत्युक्ते इदानीं वयं किं द्रष्टुं शक्नुमः, स्वप्नकालः इत्युक्ते स्वप्नः अस्माकं सृष्टिः अस्ति। पुनः इयम् अस्माकं सृष्टिः यद्यपि स्वप्नकाले सत्यमिति प्रतीयते, सत्यरूपा दृश्यते, परन्तु वयं जानीमः वास्तविकतया तद् मिथ्या एव अस्ति। एवमेव व्यवहारकालः अपि, एषः व्यवहारकालः अपि, एषा या सृष्टिः प्रजापतेः ब्रह्मणः सृष्टिः, तस्य प्रजापतेः ब्रह्मणः सृष्टौ इदानीं वयं पृथक् पृथक् रूपेण यां लीलां कुर्मः, यत्किमपि कुर्मः, तदपि प्रजापतेः कृते यथा अस्माकं कृते अस्माकं स्वप्नसृष्टिः मिथ्या इति सम्यक् स्पष्टतया अवबुध्यते खलु, तथैव प्रजापतिः अपि जानीयात् खलु। एतदेव अस्माभिः बोद्धव्यम् अस्ति। यथा इयं सृष्टिः मदरचिता सृष्टिः मिथ्या एव अस्ति, तथैव एतस्यां सृष्ट्याम् अहम् इदानीं यत् किमपि व्यवहारं करोमि, अयं व्यवहारकालः अपि मिथ्या एव अस्ति इति बोधयितुम् अयम् उपक्रमः अस्ति। अग्रे पश्यामः। ॐ पूर्णमदः
पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः स्वामी। ओम धन्यवादः स्वामी। धन्यवादः स्वामी। ओम प्रणमामि। प्रणमामि स्वामिन्। नारायण। धन्यवादः स्वामी। ओम धन्यवादः स्वामीजी। ओम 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 धन्यवादः स्वामीजी। ओम ओम। तर्हि मिलामः। अस्तु। अस्तु। ओम।